राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः अद्य प्रभृति जम्मूकश्मीरे यात्रा। राष्ट्रपतिः श्रीनगरे कश्मीरविश्वविद्यालयस्य 20तमे दीक्षान्तसमारोहे उपस्थास्यति। यात्रायाः अन्तिमे दिने राष्ट्रपतिः वैष्णोदेवी धाम्नि पुनर्निर्मितस्य पार्वती भवनस्य स्काई वॉक इत्येतस्य च उद्घाटनं विधास्यति। वित्तमन्त्रिपदासीना निर्मला सीतारमणः मोरक्को देशस्य आधिकारिकयात्रायां गमिष्यति। अन्ताराष्ट्रिय वित्तकोषस्य वार्षिके सम्मेलने सहभागितां समाचरिष्यति। अनेकैः देशैः संघटनैः च समं निवेशकद्विपक्षीय मन्त्रणासु भागं ग्रहीष्यति। G20 समूहस्य भारतीय अध्यक्षतायाः अन्तर्गतं G20 वित्तमन्त्रिणां केन्द्रीय बैंकाध्यक्षाणां चतुर्थे उपवेशने अपि सहभागितां करिष्यति। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य अद्य कोलंबो नगरीया यात्रा। हिंद महासागर रिम एसोसिएशन इत्येतस्य संघस्य सदस्यदेशानां मन्त्रीयपरिषदः 23तमे उपवेशने भागं ग्रहीष्यति। भारतं प्राप्स्यति अग्रिमवर्षेभ्यः भारतीय सागरीय परिधि संघस्य अध्यक्षताम्। इस्राएल देशेन विदेशेषु प्रकल्पिताः स्वीय सैनिकाः संघर्षे सम्मेलनार्थं स्वदेशं समाहूताः। इस्राएल हमास मध्ये प्रवर्तमाने संघर्षे साम्प्रतं यावत् आहत्य 17 शताधिकजनाः मृताः। संयुक्त राज्य अमेरिकायाः विदेशमन्त्री अद्य इस्राएल देशं प्राप्स्यति। ICC विश्वचषक स्पर्धायाम् अद्य भारत अफगानिस्तानयोः मध्ये भवेत् स्पर्धा। प्रथमे द्वन्द्वे ऑस्ट्रेलिया दलं पराजितं। भारतीयं दलं जयक्रमस्य प्रवर्तनमनसा खेलिष्यति द्वन्द्वम्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः द्विदिनात्मिकीं यात्राम् उद्दिश्य अद्य जम्मूकश्मीरं गमिष्यति। राष्ट्रपतेः पदसंभालनानन्तरं तदीया एषा प्रथमा कश्मीरयात्रा स्यात्। यात्रायाः प्रथमे दिने राष्ट्रपतिः श्रीनगरे हुतात्मवीरेभ्यः श्रद्धाञ्जलिं समर्पयिष्यति। ततः च राष्ट्रपतिवर्या श्रीनगरे स्थितस्य कश्मीर विश्वविद्यालयस्य 20तमे दीक्षान्तसमारोहे सम्मिलिता भविष्यति। एतदतिरिच्य राष्ट्रपतिपदासीना मुर्मुवर्या राजभवने स्थानीय जनजातीय समूहानां, महिला स्वयं सहायता समूहानां च सदस्यैः समं संवादं साधयिष्यति। तदीये सम्माने राजभवने आयोक्ष्यमाणे नागरिकाभिनन्दन समारोहे अपि राष्ट्रपतिवर्या उपस्थास्यति। तावत् बृहस्पतिवासरे राष्ट्रपतिः वैष्णोदेवी मन्दिरम् उपेत्य पुनः निर्मितस्य पार्वती भवनस्य अथ स्काई वॉक इत्येतस्य उद्घाटनं विधास्यति। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणः मोरक्को देशस्य आधिकारिकयात्रायाम् अस्ति। स्वीय यात्रावधौ वित्तमन्त्री विश्व बैंक समूहस्य अथ च अन्ताराष्ट्रिय मुद्राकोषस्य वार्षिकोपवेशने भागग्रहणं करिष्यति। सममेव वित्तमन्त्री अन्योपवेशनेषु अपि भागग्रहणं करिष्यति। एतानि उपवेशनानि अद्य आरभ्य अक्टोबर् मासस्य 15 दिनाङ्कं यावत् मोरक्को देशस्य माराकेच् इत्यत्र समायोज्यमानानि सन्ति। एतेषु वार्षिकोपवेशनेषु अनेकेषां देशानां वित्तमन्त्रिणः, केन्द्रीय बैंकाधिकारिणः अपि भागं ग्रहीष्यन्ति। निर्मला सीतारमण वर्यया सह एकं प्रतिनिधिमण्डलम् अपि मोरक्को देशं प्राप्तवत्। एतस्मिन् वित्तमन्त्रालयस्य भारतीय रिजर्व बैंकस्य च अधिकारिणः सम्मिलिताः सन्ति। सहैव वित्तमन्त्रिपदासीना निर्मला सीतारमणः भारतीय रिजर्व बैंकस्य गवर्नर पदासीनः शक्तिकान्त दासः G20 समूहस्य वित्तमन्त्रिणाम् अथ च केन्द्रीय बैंकानां गवर्नर पदासीनानां चतुर्थोपवेशनस्य सहाध्यक्षतामपि करिष्यतः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य श्रीलङ्कादेशस्य कोलंबो नगरे भारतीय सागरीय परिधि संघस्य सदस्यदेशानां मन्त्रिपरिषदः 23तमे सम्मेलने सहभागितां समाचरिष्यति। अत्र उपवेशने भारतं 23 वर्षतः 25 वर्षेभ्यः भारतीय सागरीय परिधि संघस्य उपाध्यक्षपद भूमिकां निभालयिष्यति।
ततः अनन्तरं च भारतं वर्षत्रयाय उक्तसङ्घस्य अध्यक्षपदभारमपि सम्भालयिष्यति। अत्र उपवेशने भारतीय सागरीय परिधिसङ्घस्य प्रवर्तमानानां गतिविधीनां समीक्षा करिष्यते। अथ भविष्ये सहयोगदिशा निर्णयः अपि समाचरिष्यते। स्वीये त्रिदिनात्मके श्रीलङ्का यात्रावधौ डॉक्टर जयशंकरः कोलंबो नगरे आयोक्ष्यमाणायां द्विपक्षीय वार्तायामपि सहभागितां समाचरिष्यति। हमास समूहद्वारा कृतस्य आक्रमणस्य अनन्तरं दक्षिण कोरियावासिनः इस्रायेल देशात् स्वदेशं प्रत्यागताः। तेल अवीव इत्यतः प्रायः 200 संख्याकाः दक्षिण कोरियावासिनः स्वीकृत्य विमानमेकं दक्षिण कोरिया देशस्य इंचियोन विमानस्थलं प्राप्नोत्। दक्षिण कोरिया देशस्य विदेशमन्त्री पार्क जिन इत्येषः संसूचितवान् यत् सर्वे अपि दक्षिण कोरियावासिनः ततः कुशलिनः प्रत्यागताः सन्ति इति। अन्ताराष्ट्रिय मुद्राकोशम् अर्थात् IMF इत्येतत् संस्थानम् आगामि वर्षाय जगतः अर्थव्यवस्थानां विकासदरम् अवलम्ब्य पूर्वानुमानं प्रकटितवत्, यत्र भारतीयार्थव्यवस्थायाः विकासदरमितिः जगति सर्वाधिकम् अर्थात् 6.3% भविष्यति इति अनुमानम् अभिव्यक्तवत्। अन्ताराष्ट्रिय मुद्राकोशस्य एतम् अनुमानम् अवलम्ब्य प्रधानमन्त्री नरेन्द्र मोदी मोदं व्यक्तवान्। अथ सामाजिक सञ्जालपटले X इत्यत्र लिखितवान् यत् अस्माकं जनानां शक्तिः कौशलं च भारतं जगति विकासनवाचारयोः एकं पावर् हाउस् इत्येतद्रूपत्वेन विकसितम्। वयं समृद्ध भारत दिशि निजयात्रां दृढतया प्रवर्तयिष्यामहे। नैजं परिष्कारगतं पन्थानम् इतोपि अग्रे वर्धिष्यामहे। अधुना अल्पविरामस्य अनन्तरं पुनः मिलामः अत्र डीडी न्यूज़ वाहिन्यामेव। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। विरामस्य अनन्तरं पुनः भवतां स्वागतं। वार्ताः पुनः श्रूयन्ताम्। संयुक्त राज्य अमेरिकायाः राष्ट्रपतिः जो बाइडेन इत्येषः उक्तवान् यत् इस्रायेल देशं विरुध्य हमास आतङ्किगुल्मस्य घातकम् आक्रमणं दृष्ट्वा संयुक्त राज्य अमेरिकायां क्षतेः आशंका अस्ति। अतः संघीयाभिकरणानि तत्र सजवं दृष्टिं सन्धारयन्ति। संयुक्त राज्य अमेरिकायाः राष्ट्रपतिः एकस्मिन् सामाजिके सञ्जालपटले उक्तवान् यत् द्वयोः देशयोः मध्ये गहनसम्बन्धकारणेन इस्रायेल देशस्य घटना संयुक्त राज्य अमेरिकायां निवसद्भ्यः इस्रायेल परिवारेभ्यः महती दुःखावहा अस्ति। सः उक्तवान् यत् संयुक्त राज्य अमेरिकायाः जनता इस्रायेल देशम् आलक्ष्य दुरापादितस्य आक्रमणस्य दुःखेन सहैव सहस्रवर्षतः यहूदी समुदायं प्रति विरोधवादम् उत्पीडनं च अनुभवति। बाइडेन इत्येषः एतदपि कथितवान् यत् सः प्रधानमन्त्रिणा बेन्जामिन् नेतन्याहू इत्यनेन समं संवादं कृतवान् अथ संयुक्त राज्य अमेरिकायाः समर्थनम् अथ इस्रायेल देशस्य सुरक्षां निध्याय प्रबल प्रतिबद्धतां पुनः उदीरितवान्। चलच्चित्र जगतः महानायकस्य अमिताभ बच्चन इत्येतस्य अद्य जन्मदिनम् अस्ति। तदीय प्रशंसकाः विशेषरूपेण अद्य तस्य जन्मदिनम् आचरन्तः सन्ति। 2019-तमवर्षे अद्यतने एव दिने अमिताभः जन्म अलभत। उत्कृष्टाय अभिनयाय 50 सः लोकानां हृत्सु राजते। 200 चलच्चित्रेषु अभिनयं कृतवते अमिताभवर्याय दूरदर्शन परिवारस्य पक्षतया अनन्ताः शुभकामनाः। फिल्मी करियर में सैकड़ों हिट फिल्में दी और इसी के चलते ये फिल्म जगत के शहंशाह। प्रधानमंत्री नरेन्द्र मोदी गतदिने एशिया क्रीडासु सहभागकर्तृभिः भारतीय क्रीडकदलैः सह संवादं कृतवान्, ताञ्च सम्बोधितवान्। प्रधानमंत्री द्वारा एषः कार्यक्रमः एशिया क्रीडासु क्रीडकानाम् उत्कृष्ट प्रदर्शनाय, वर्धापनाय, प्रेरणायै च आयोजितः आसीत्। भारतेन एशिया क्रीडासु 28 स्वर्णपदकानि समेत्य आहत्य 70 पदकानि विजितानि सन्ति। एतस्मिन् कार्यक्रमे एशिया क्रीडायाः प्रतिभागिनः भारतीयदलीयाः क्रीडकाः, तेषां परामर्शदातारः, भारतीय ओलम्पिक संघस्य अधिकारिणः, राष्ट्रियखेल महासंघानां प्रतिनिधयः, अन्ये च युवकार्यक्रमाणां खेलमन्त्रालयस्य च अधिकारिणः उपस्थिताः आसन्।
अत्रावसरे प्रधानमन्त्री मद्यपदार्थान् विरुध्य युवजनान् जागरूकान् कर्तुं क्रीडकान् प्रति आह्वानं कृतवान्। तत्र क्रमे क्रीडकान् सम्बोधयन् प्रधानमन्त्री मोदी उक्तवान् यत् अहं गर्वान्वितः अस्मि यतः अस्माकं नारीशक्तिः एशिया क्रीडासु अत्युत्तमं प्रदर्शनम् अकरोत्। एतेन भारतस्य पुत्रीणां सामर्थ्यपरिचयः अपि जायते। मुझे इस बात का भी गर्व है कि हमारी नारी शक्ति ने इन खेलों में जबरदस्त प्रदर्शन किया है। जिस जज्बे के साथ हमारी महिला खिलाड़ियों ने अपना प्रदर्शन किया वो बताता है कि भारत की बेटियों का सामर्थ्य क्या है। भारत ने एशियन गेम्स में जितने मेडल जीते हैं उनमें से आधे से ज्यादा हमारी फीमेल एथलीट ने जीते हैं। बल्कि इस ऐतिहासिक सफलता का शुभारंभ भी हमारी महिला क्रिकेट टीम ने ही किया था। बॉक्सिंग में बेटियों ने सबसे ज्यादा मेडल जीते। ट्रैक एंड फील्ड्स में तो ऐसा लग रहा था कि जैसे हमारी बेटियां सबसे आगे निकलने के लिए ही उतरी हैं। आईसीसी विश्व चषक प्रतियोगितायाम् अद्य भारतीय क्रिकेट दलं द्वितीयां स्पर्धां क्रीडितुम् अफगानिस्तान दलं क्रीडाङ्गणे सम्मुखीकरिष्यति। दिल्ल्यां क्रीड्यमानायां स्पर्धायां भारतीय दलस्य दृष्टिः स्पर्धां जेतुं भविष्यति। भारतेन तावत् प्रथमस्पर्धायाम् ऑस्ट्रेलिया दलं पराजितम् आसीत्। आईसीसी इत्यस्य एकदिवसीय विश्व चषक प्रतियोगितायां इंग्लैंड दलं प्रथमक्रीडायां पराजयानन्तरं पुनः क्रीडायां प्रविष्टम्। बांग्लादेशदलं विरुध्य डेविड मलान इत्येषः 40+ धावनाङ्कान् अर्जितवान्, येन इंग्लैंड दलेन आहत्य 64+ धावनाङ्कानां लक्ष्यं निर्मितम्। अथ रीस टॉपली इत्यस्य तीव्रकन्दुकक्षेपस्य समक्षं बांग्लादेशदलं 27+ धावनाङ्कान् एव निर्मितवत्। स्पर्धाम् एतां विजित्य इंग्लैंड दलेन विश्वचषके स्वीयं स्थानम् अधिगतम्। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्। समाज की बेड़ियां तोड़कर हासिल किए अनोखे मुकाम।